शनाम इति ना शम्मा नो देवी देवीरभिष्टये अभिष्टय आपो भवन्तु भवन्तु पीतये पीतय इति पीतये शय्या योरभि अभिस्रवन्तु स्रवन्तु नाम इति ना ईशानावायाणां वायाणां शयन्तीश्चर्षणीनां चर्षणीनामिति चर्षणीनाम् अपो याजामि याजामि भेषजं भेषजमिति भेषजं यत्सु मे सोमो अब्रवीदन्द विश्वानि भेषजा अग्निं च विश्वशम्भुवम् आवः प्रणीत भेषजं वरुधं तन्मे मम योक् च सूर्यं दृशे इदमाप प्रवहतयल् किञ्च दुरितं मयि यद्वाहमभिदु द्रोहयद्वाशेप उतामृतम्